ॐ श्री दुर्गायै नमः। अथ चतुर्थः ध्यानम्। ॐ कालाभ्रवं कटाक्षेरिरकुलभयदां मौलिबद्धेन्दुरेखा शङ्खं चक्रं कृपाणं त्रिशिखमपि करेर् उद्वहन्तीं त्रिनेत्रा सिंहस्कन्धाधिरूढं त्रिभुवनमखिलं तेजसा पूरयन्तीं ध्यायेद् दुर्गां जयाख्यां त्रिदश परिवृतां सेवितां सिद्धिकामैः। ॐ ऋषिरुवाच शक्रादयः सुरगणा निहतेति विर्जे तस्मिन् दुरात्मनि सुरारिवणे च दिव्या तां तुष्टुभुः प्रणते नम्रशिरोधरांसा वाग्भिः प्रहर्षपुलकोद्गमचारुदेहः दिव्या जया ततमिदं जगदात्मशक्त्या निःशेषदेवगणशक्तिसमूहमूर्त्या तामम्बिकाम् अखिलदेवमहर्षिपूज्यां भक्त्या नतः स्म विदधातु शुभानिशानः। यस्याः प्रभावमतुलं भगवान् अनन्तो ब्रह्मा हरश्च न हि वक्तुमलं बलं च सा चण्डिकाखिलजगत् परिपालनाय नाशाय चाशुभभयस्य मतिं करोतु। जाश्रीः स्वयं सुकृतीनां भवनेष्वलक्ष्मीः पापात्मनां कृतधियं हृदयेषु बुद्धिः श्रद्धा सतं कुलजनप्रभवस्य लज्जा तां त्वां नतः स्म परिपालय देवि विश्वम्। किं वर्णयाम तव रूपम् अचिन्त्यमेतत् किं चाति वीर्यमसूरक्षयकारि भूरि किं चाहवेषु चरितानि तवाद्भुतानि सर्वेषु देव्यसूरदेवगणादिकेषु हेतुः समस्त जगतं त्रिगुणापि दोषैर् न ज्ञायसे हरिहरादिभिरप्यपारा सर्वाश्रयाखिलमिदं जगदं सम्भूतम् अव्याकृता हि परमा प्रकृतिस्त्वमाद्या यस्याः समस्तसुरता समुदीरणेन तृप्तिं प्रयाति सकलेषु मुखेषु देवी स्वाहासि वै पितृगणस्य च तृप्तिहेतुरुच्चार्यसि तोमत एव जनैः स्वधा च जामुक्तिहेतुरविचिन्त्य महाव्रता त्वम् अभ्यस्यसे सुनियतेन्द्रियतत्त्वसारैः मोक्षार्थिभिर्मुनिभिरस्तसमस्तदोषैर्विद्यासि सा भगवती परमा हि देवी शब्दात्मिका सुविमलर्गजजुषां निधानम् उद्गीतरम्य पदपाठवतं च साम्नां देवी त्रयी भगवती भवभावनाय वार्ता च सर्वजगतं परमार्तिहन्त्री मेधासि देवी विदिताखिलशास्त्रसारा दुर्गासि दुर्गभवसागरनौरसङ्गा श्रीः कोयिटभारि हृदयैककृताधिवासा गौरी त्वमेव शशिमौलिकृतप्रतिष्ठा ईषत्सहासममलं परिपूर्णचन्द्र बिम्बानुकारि कनकोत्तमकान्तिकान्तम् अत्यद्भुतं प्रहृतं मातरुषा तथापि वक्त्रं विलोक्य सहसा महिषासुरेण दृष्ट्वा तु देवी कुपितं भ्रुकुटीकराळम् उद्यच्छ शाङ्कसदृशच्छविजन्न सद्यः
प्राणान् मुमोच महिषस्तदतीव चित्रम् क्वैर्जिव्यत हि कुपितान्तकदर्शनेन देवी प्रसीद परमा भगवति भवाय सद्यो विनाशयसि कोपवती कुलानि विज्ञातमेतद् अधुनैव जदस्तमेतन् नीतं बलं सुविपुलं महिषासुरस्य ते सम्मत जनपदेषु धनानि तेषां जशंसि न च सेदति धर्मवर्गः धन्यास्त एव निभृतात्मजभृत्यदारा येषां सदाभ्युदयदा भवति प्रसन्ना धर्म्याणि देवि सकलानि सदैव कर्मान् अत्यादृतः प्रतिदिनं सुकृति करोति स्वर्गं प्रयाति च ततो भवति प्रसादान् लोकत्रयेऽपि फलदाननुदेवि तेन दुर्गे स्मृता हरसि भीतिमशेषजन्तोः स्वस्थैः स्मृता मतिमतीव शुभां ददासि दारिद्र्य दुःख भयहारिणी का त्वदन्या सर्वोपकार करणाय सदार्द्रचित्ता एभिर्हत्यैर्जगदोपैति सुखं तथैते कुर्वन्तु नाम नरकाय चिराय पापं संग्राम मृत्युमधिगम्य दिवं प्रयान्तो मत्तेतेनो न महितान् विनिहंसि देवी दृष्ट्वैव किं न भवति प्रकरोति भस्म सर्वासुरानरिषु जद्वहिणोऽसि शस्त्रं लोकान् प्रयान्तु रिपवोऽपि हि शस्त्रपूता इत्थं मतिर्भवति सोऽपितेति साध्वी खड्गप्रभानि करविस्फुरणैस्तथोग्रैः शूलाग्रकान्तिनिवहेन दृशोऽसुराणां जन्नागत विलयमांसु मदेन्दुखण्ड जोज्ञाननं तव विलोकयतां तदेतत् दुर्वृत्तवृतशमनं तव देवि शीलं रूपं तथेतद्विचिन्त्य मतुल्यमन्यैः वीर्यं च हन्तृहृतदेव पराक्रमाणां वैरिष्ठोऽपि प्रकटितैव दया त्वयेतथं केनोपमा भवतो तस्य पराक्रमस्य रूपं च शत्रुभयकार्यतिहारिस्पुत्र चित्ते कृपा समरनिष्ठुरता च दृष्ट्वा त्वयैव देवि वरदे भुवनत्रयेऽपि त्रैलोक्यमेतदखिलं रिपुनाशनेन त्रातं त्वया समरमूर्धनितेऽपि हत्वा नीतादिवं रिपुगणा भयमप्यपास्तम् अस्माकम् उन्मत्तसुरारिभवं नमस्ते शूलेन पाहि नो देवी पाहि खड्गेन चाम्बिके घण्टाशोनेन न पाहि चापज्जानिः शोनेन च प्राच्यां रक्ष प्रतीच्यां च चण्डिके रक्ष दक्षिणे ब्राह्मणेनात्मशूलस्य उत्तरस्यां तथेश्वरी सौम्यानि जानि रूपाणि त्रैलोक्ये विचरन्ति ते जानि चात्यर्थघोराणि तैरक्षास्मांस्तथा भुवम् खड्गशूलगदादीनि चानि चास्त्राणि तेऽम्बिके करपल्लवसङ्गीनि त्वयिरस्मान् रक्ष सर्वतः ऋषिरुवाच एवं स्तोता सुरैर्दिव्यैः कुसुमैर्नन्दनोद्भवैः अर्चिता जगतां धात्री तथा गन्धानुलेपनैः भक्त्या समस्तस्त्रिदशैर्दिव्यैर्धूपैस्तु धूपिता प्राह प्रसाद सोमुखी समस्तान् प्रणतान् सुरान् देव्योवाच ब्रियतां त्रिदशः सर्वे जनस्मत्तोऽभिवाञ्छितं देवा ऊचुः भगवत्या कृतं सर्वं न किञ्चित् अवशिष्यते जदयं निहतः शत्रुरस्माकं महिषासुरः यदि चापि वरोदेयस्तो यस्माकं महेश्वरी संस्मृता त्वं नो हिंसेथः परमापदः जश्च मर्त्यः स्तवैरेभिस्त्वां तोष्यत्यमलानने
तस्य विद्यार्थिविभवैर्धनदारादिसम्पदां ब्रूत येस्मत् प्रसन्नात्वं भवेथः सर्वदाम्बिके। ऋषिरुवाच इति प्रसीदिता देवी जगतोऽर्थे तथात्मनः तथेत्युक्त्वा भद्रकाली बभुवान्तर्हिता नृप। इत्येतत् कथितं भूप सम्भूता सा यथा पुरा देवी देव शरीरेभ्यो जगत्त्रय हितैषिणी। पुनश्च गौरीदेह सा समुद्भूता यथा भवं वधाय दृष्टदैत्यानां तथा शुम्भनिशुम्भयोः रक्षणाय च लोकानां देवानाम् उपकारिणी। तच्छृणोषो मयाख्यातं यथावत् कथयामि ते। ह्रीं ॐ जय जय श्री मार्कण्डेय पुराणे सावर्णिके मनन्तरे देवी महात्म्ये चतुर्थः श्री जगदम्बार्पणमस्तु।